Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sri Abhirami Stotram. It is a slokam in praise of and as a prayer to Sri Abhirami Devi, a manifestation of Sri Parvati Devi. Sri Abhirami Devi is the consort of Lord Sri Amritakateshwara at Tirukadayur, Tamil Nadu. नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टते मातः अभिरामी नमोऽस्तु ते चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तु ते सुधाकटेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते कल्याणी मङ्गलं देहि जगन्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामी नमोऽस्तु ते राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनी सौभाग्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते गणेशस्कन्दजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामी नमोऽस्तु ते सुवासिनि प्रिये मातः सौमाङ्गल्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते मार्कण्डेयमहाभक्त सुब्रह्मण्यसुपूजिते श्रीराजराजेश्वरी त्वम् अभिरामी नमोऽस्तु ते सान्निध्यं कुरु कल्याणी मम पूजा गृहे शुभे बिम्बे दीपे तथा पुष्पे हरिद्रा कुङ्कुमे मम अभिराम्या इदं स्तोत्रं यः पठेत् शक्तिसन्निधौ आयुर्बलं यशोवर्चो मङ्गलं च भवेत् सुखम् इति श्री अभिरामी भट्टर्कृत अभिरामी स्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी अभिरामी नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व अभिरामी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष अभिरामी. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama
Rama Rama Hare Hare, Hare Krishna Krishna, Krishna Krishna Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.